ओम श्री परमात्मने नमः। गीताभ्यासे 14-26 मांचयो व्यभिचारेण प्लस 14-27 ब्रह्मणो हि प्रतिष्ठाहम्। मांचयो व्यभिचारेण भक्तियोगेन सेवते। पदच्छेदे मां च यः अव्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते। पदच्छेदे सः गुणान् समतीत्य एतान् ब्रह्मभूयाय कल्पते। ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च। ब्रह्मणः हि प्रतिष्ठा अहम् अमृतस्य अव्ययस्य च। शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च। पदच्छेदे शाश्वतस्य च धर्मस्य सुखस्य एकांतिकस्य च। वाक्यांशशः विश्लेषण। I have the columns here. अनुक्रमाङ्कः, कर्तृपदीयाः, कर्मपदीयाः, अन्ये सुबन्ताः, विधेयाः, अव्ययानि, कृदन्ताः, तिङन्ताः। यः माम् अव्यभिचारेण भक्तियोगेन च सेवते सः एतान् गुणान् समतीत्य ब्रह्मभूयाय कल्पते। अहम् अमृतस्य अव्ययस्य च ब्रह्मणः प्रतिष्ठा हि अस्मि। शाश्वतस्य धर्मस्य च एकान्तिकस्य सुखस्य च प्रतिष्ठा अस्मि अहम्। अन्वयशः शब्दाभ्यासः। यः च माम् अव्यभिचारेण भक्तियोगेन सेवते। यः यत् सर्वनाम, अत्र पुल्लिङ्गं प्रथमा एकवचनं, च अव्ययम् एंड माम् अस्मत् सर्वनाम द्वितीया एकवचनम्, अव्यभिचारेण अव्यभिचार विशेषणम्, अत्र पुल्लिङ्गं तृतीया एकवचनं, न व्यभिचारः यस्य सः अव्यभिचारः बहुब्रीहि। व्यभिचारः विगतः अभिचारः यस्मात् सः। अभिचारः प्रॉपर कॉन्डक्ट, व्यभिचारः करप्ट कॉन्डक्ट। भक्तियोगेन भक्तियोग पुल्लिङ्गं तृतीया एकवचनं, भक्त्या योगः इति भक्तियोगः तृतीया तत्पुरुषः। सेवते सेव धातोः लटि प्रथमपुरुषः एकवचनं, सेव शेवुं शेवृं सेवने, टू सर्व, टू डिवोट oneself, टू प्रैक्टिस। भ्वादिः प्रथमगणीयः आत्मनेपदी सकर्मकः सेट। सः एतान् गुणान् समतीत्य ब्रह्मभूयाय कल्पते। सः तत् सर्वनाम, अत्र पुल्लिङ्गं प्रथमा एकवचनं, एतान् एतत् सर्वनाम, अत्र पुल्लिङ्गं द्वितीया बहुवचनं, गुणान् गुण क्वालिटी पुल्लिङ्गं द्वितीया बहुवचनं, समतीत्य समती सम प्लस अति प्लस इ धातोः ल्यबन्तं, समति द्वितीयगणीयः परस्मैपदी, टू गो कंप्लीटली बियॉन्ड, टू गो थ्रू, क्रॉस ओवर, टू सरपास, टू एक्सेल, टू अवॉइड, टू पास, इलैप्स। ब्रह्मभूयाय ब्रह्मभूय पुल्लिङ्गं चतुर्थी एकवचनं, ब्रह्मणि भूयः इति ब्रह्मभूयः सप्तमी तत्पुरुष। ब्रह्मणि ब्रह्मन् नपुंसकलिङ्गं सप्तमी एकवचनं, ब्रह्मन् नॉइटर। बृहमनिन् नकारस्य अकारे ऋतु रत्वं उणाधिः 4.145। The supreme being, regarded as impersonal and divested of all quality and action. According to the Vedantins, Brahman is both the efficient and the material cause of the visible universe, the all-pervading soul and spirit of the universe, the essence from which all created things are produced and into which they are absorbed. अस्ति तावन् नित्य शुद्ध बुद्ध मुक्त स्वभावं सर्वज्ञं सर्वशक्ति समन्वितं ब्रह्म। This is
This is from Shankar Bhashya. Yeah. Okay. Yet प्रयत्न्यभिसंविशन्ति यत् प्रयन्ति अभिसंविशन्ति तत् विजिज्ञासस्व तद् ब्रह्म इति तैत्तिरीय उपनिषद समीभूता दृष्टिः त्रिभुवनमपि ब्रह्म मनुते दर्शनं तस्य लाभः स्यात् त्वं हि ब्रह्ममयो निधि भूयः पुल्लिङ्गं प्रथमा एकवचनं भूयं the state of being or becoming as in Brahma Bhuyam, Dasharati Bhuyam. So Bhuyam is Napusakalingi, Bhuya is Pullingi. Kalpate, Krup Dhatoho Lati, Prathama Purusha Ekvachanam, Krup Krupung Samarthe, to be able, Bhadihi, Vrutadihi Dyutadihi. प्रथमगणीयः आत्मनेपदी अकर्मकः वेट् अहं हि अमृतस्य अव्ययस्य च ब्रह्मणः अहम् अस्मत् सर्वनाम हि अव्ययम् ओन्ली अमृतस्य अमृत नॉट डाइंग विशेषणम् अत्र नपुंसकलिङ्गं षष्ठी एकवचनम् अव्ययस्य अव्यय इम्परिशेबल विशेषणम् अत्र नपुंसकलिङ्गं षष्ठी एकवचनं च अव्ययम् एंड ब्रह्मणः ब्रह्मन् नपुंसकलिङ्गं षष्ठी एकवचनं ब्रह्मन् we have read just now earlier Brahmanin nakarasya akare rato ruto ratvam etc. The supreme being regarded as impersonal and diverse and all that. शाश्वतस्य धर्मस्य च शाश्वतस्य शाश्वत इटर्नल विशेषणम् अत्र पुल्लिङ्गं षष्ठी एकवचनं धर्मस्य धर्म राइचस कॉन्डक्ट पुल्लिङ्गं षष्ठी एकवचनम् एकान्तकस्य सुखस्य च प्रतिष्ठा अस्मि एकान्तिकस्य एकान्तिक विशेषणम् अत्र नपुंसकलिङ्गं षष्ठी एकवचनम् एकस्यान्तिकम् इति एकान्तिकम् अंतिकम अंतिक एडजेक्टिव अंतः सामीप्यम अस्य अस्ति इति मत्वर्थीयः ठन् अकॉर्डिंग टू निरुक्तम फ्रॉम आ प्लस नी अंतिकम कस्मात् आनीतं भवति सन्निकृष्टत्वात् नियर proximate with genitive or ablative as per this Panini Sutram 2.3.34 वैरमंतिकम आसाद्य यह प्रीतिं कर्तुम इच्छति मृन्मयस्येव मग्नस्य भग्नस्य यथा संधिर्न विद्यते reaching to the end of reaching to nasantika lasting till until as far as up to षट्त्रिंशदाब्दिकं चर्यं गुरौ त्रैवेदिकं व्रतम् Here antikam shabd is not there. Grahanantikam. Antikam nearness, proximity, vicinity, presence. Natyajanti mamantikam hitobdesh. Ekantikam final, conclusive. Sukhasya, sukha, happiness. Napusakalingam shashti ekvajanam. Pratishtha, Srilingam. Prathama ekvajanam. Pratishtha, resting, remaining, situation, position.
धर्मो विश्वस्य जगत प्रतिष्ठा. Mahanarayan Upanishad. So different quotations are given. A house, residence, home, habitation, fixity, stability, strength, permanence, firm basis. Basis, foundation, site, prop, stay, support, different meanings. Also endorsed by different quotations. Asmi. अस धातोः लटि उत्तम पुरुषः एकवचनम्. अस असंग भुवि टू बी टू एग्जिस्ट अदादि द्वितीयगणीयः परस्मैपदी अकर्मकः से. अन्वयार्थाः ओवरऑल मीनिंग. यः च माम् अव्यभिचारेण भक्तियोगेन सेवते. He who serves me with unwavering devotion. सः एतान् गुणान् समतीत्य ब्रह्मभूयाय कल्पते. He, on transcending the qualities and qualitativeness, attains Brahman, the final beatitude. Ahami pratishtha asmi. I am the repose. Amrutasya avyasya cha brahmanah, of the perennial imperishable Brahman. Shashvatasya dharmasya cha, also of the eternal righteousness. Ekantikasya sukhasya cha, and of the ultimate happiness. Chando विश्लेषणम्. मां च यो व्यभिचारेण अष्टक्षाणि भिचारे एतेषां मात्राः एका द्वे द्वे भक्तियोगेन सेवते अष्टक्षाणि न सेव एतेषां मात्राः एका द्वे एका सगुणान् समतीत्यैतान् अष्टक्षाणि मतीत्यै एतेषां मात्राः एका द्वे द्वे ब्रह्मभूयाय कल्पते अष्टक्षाणि यकल्प एतेषां मात्राः एका द्वे एका. अस्मिन् चतुर्दशाध्याये 26तमे श्लोके अनुष्ठुप् छन्दः. ब्रह्मणो हि प्रतिष्ठाहम्. अष्टक्षाणि प्रतिष्ठा एतेषां मात्राः एका द्वे द्वे. अमृतस्य व्ययस्य च अष्टक्षाणि व्ययस्य एतेषां मात्राः एका द्वे एका. शाश्वतस्य च धर्मस्य अष्टक्षाणि च धर्मस्य एतेषां मात्राः एका द्वे द्वे. सुखस्यैकान्तिकस्य च अष्टक्षाणि अन्तिकस्य एतेषां मात्राः एका द्वे एका. अस्मिन् चतुर्दशाध्याये 27तमे श्लोके अनुष्टुप् छन्दः. स्वाध्यायः नोट्स ऑफ सेल्फ स्टडी. The thought that bhakti yoga or bhakti should be devoid of vyabhichara was also mentioned in Mai Chananya Yogena Bhaktiravyabhicharini. Avyabhicharini Bhakti. That was in 13-10. So, Ananya Yogena. Ananya Yoga makes bhakti avyabhicharini. Rather, Ananya Bhakti is avyabhicharini bhakti. The avyabhicharini, that is Ananya Bhakti, is also detailed as Ananyaschintayanto mam ye jana paryupasate 9-22. In Shankar Bhashyam, the phrase Brahma Bhuyaya Kalpate is explained as Brahma Bhuyaya Bhavanam Bhuyaha, Brahma Bhuyaya Brahma Bhavanaya Mokshaya Kalpate Samartho Bhavati Ityartha. This thought, Brahma Bhuyaya Kalpate, was mentioned earlier also. See, Sayogi Brahma Nirvanam Brahma Bhutodi Gacchati. There are three aspects covered in Shloka 14-26. Avyabhichari Bhakti Yoga, that is Bhakti Yoga devoid of Vyabhichara. Gunan Samatitya, transcending all qualities and qualitativeness. Brahma Bhuyaya Kalpate, attaining the final beatitude. In Shloka 14-27, it is stated that Amrutasya Avyasya cha Brahmanaha Ahami Pratishtha Asmi. I am the repose of the permanent, imperishable Brahman. So, Brahma Bhuyaha Brahma Bhavanam is the same as taking repose in me.
This study is complete with Padachhedaha, Vakyavishesha Visheshanam, Shabdabhyasaha, Chando Visheshanam, Anvayarthaha, and notes of self-study. The text can be read and downloaded from my blog post, to which links are given in the description box. Shubhamastu.